श्री आदित्यद्वादशनाम स्तोत्रम्। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदश्वश्च, अष्टमं तु विभावसुः, नवमं दिनकृतं प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च, द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःस्वप्नो नश्यते तस्य सर्वदुःख च नश्यति, दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। इति श्री आदित्यद्वादशनाम स्तोत्रं सम्पूर्णम्।